ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्दोष्टुयमानोऽप्यगुणो विधुर्विजयते तरां पूर्वार्धे कुत्कथितास्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादौ तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। चुरादिप्रकरणस्य अस्माकं क्रमे तत्र 19 पाठः गतपाठः प्रवृत्तः। अस्मिन् 19 पाठे क्षन्तव्यः 19 पाठः गतपाठः प्रवृत्तः। अस्मिन् 19 पाठे अस्माभिः भाषार्थकाः धातवः पठिताः। ते च एवं पीजि लुजि भजि लघि त्रसि पिसि कुसि दशि इति एते। पिजि इति धातुतः आरभ्य दशि इति धातुं यावत् अस्माभिः धातूनां रूपाणि उक्तानि। णिच् पक्षे अपि णिजभावपक्षे अपि। गतपाठे या कापि व्याख्यापङ्क्तिः नैव दृष्टा, अतः वयम् अधुना अग्रिमस्य पाठस्य आरम्भं कुर्मः। अधुना तावत् अस्मत्क्रमे चुरादिप्रकरणस्य अस्य 30 पाठः अथवा 30तमः पाठः आरब्धो भवति। तत्र अग्रे धातुः पठ्यते अस्माभिः अधुना कुशि इति। भाषार्थकेषु एव अन्यतमः धातुः कुशि इति। णिचि नुमि च सति कुञ्चि इति धातुः सिद्धः भवति। लटि परस्मैपदपक्षे कुञ्चयति कुञ्चयतः कुञ्चयन्ति कुञ्चयसि कुञ्चयत्थः कुञ्चयथ कुञ्चयामि कुञ्चयावः कुञ्चयामः। आत्मनेपदपक्षे कुञ्चयते कुञ्चयेते कुञ्चयन्ते कुञ्चयसे कुञ्चयेथे कुञ्चयध्वे कुञ्चये कुञ्चयावहे कुञ्चयामहे। ततः लिटि परस्मैपदपक्षे कुञ्चयान् चकार कुञ्चयान् चक्रतुः कुञ्चयान् चक्रुः कुञ्चयान् चकर्थ कुञ्चयान् चक्रथुः कुञ्चयान् चक्र कुञ्चयान् चकार कुञ्चयान् चकर कुञ्चयान् चक्रुव कुञ्चयान् चक्रुम। भुवि लिटि कुञ्चयां बभूव कुञ्चयां बभूवतुः कुञ्चयां बभूवुः कुञ्चयां बभूविथ कुञ्चयां बभूवथुः कुञ्चयां बभूव कुञ्चयां बभूव कुञ्चयां बभूविव कुञ्चयां बभूविम। असि लिटि कुञ्चयामास कुञ्चयामासतुः कुञ्चयामासुः कुञ्चयामासिथ कुञ्चयामासथुः कुञ्चयामास कुञ्चयामास कुञ्चयामासिव कुञ्चयामासिम। आत्मनेपदपक्षे कुञ्चयान् चकार कुञ्चयान् चक्रतुः कुञ्चयान् चक्रुः कुञ्चयान् नैव कुञ्चयान् चक्रे कुञ्चयान् चक्राते कुञ्चयान् चक्रिरे कुञ्चयान् चकृषे कुञ्चयान् चक्राथे कुञ्चयान् चकृड्भे कुञ्चयान् चक्रे कुञ्चयान् चक्रुवहे कुञ्चयान् चक्रुमहे। ततः लुट्लकारः भवति परस्मैपदपक्षे कुञ्चयिता कुञ्चयितारौ कुञ्चयितारः कुञ्चयितासि कुञ्चयितास्थः कुञ्चयितास्था कुञ्चयितास्मि कुञ्चयितास्वः कुञ्चयितास्मः। आत्मनेपदपक्षे कुञ्चयिता कुञ्चयितारौ कुञ्चयितारः कुञ्चयितासे कुञ्चयितासाथे कुञ्चयिताध्वे कुञ्चयिताहे कुञ्चयितास्वहे कुञ्चयितास्महे। लृटि परस्मैपदपक्षे कुञ्चयिष्यति कुञ्चयिष्यतः कुञ्चयिष्यन्ति कुञ्चयिष्यसि कुञ्चयिष्यथः कुञ्चयिष्यथ कुञ्चयिष्यामि कुञ्चयिष्यावः कुञ्चयिष्यामः। आत्मनेपदपक्षे कुञ्चयिष्यते कुञ्चयिष्येते कुञ्चयिष्यन्ते कुञ्चयिष्यसे कुञ्चयिष्येथे कुञ्चयिष्यध्वे कुञ्चयिष्ये कुञ्चयिष्यावहे कुञ्चयिष्यामहे। लोटि परस्मैपदपक्षे कुञ्चयतु कुञ्चयतात् कुञ्चयतां कुञ्चयन्तु कुञ्चय कुञ्चयतात् कुञ्चयतं कुञ्चयत कुञ्चयानि कुञ्चयाव कुञ्चयाम। आत्मनेपदपक्षे कुञ्चयतां कुञ्चयेतां कुञ्चयन्तां कुञ्चयस्व कुञ्चयेथां कुञ्चयध्वं कुञ्चयै कुञ्चयावहै कुञ्चयामहै। ततः लङि परस्मैपदपक्षे अकुञ्चयत् अकुञ्चयताम् अकुञ्चयन् अकुञ्चयः अकुञ्चयतम् अकुञ्चयत अकुञ्चयम् अकुञ्चयाव अकुञ्चयाम। आत्मनेपदपक्षे अकुञ्चयत अकुञ्चयेताम् अकुञ्चयन्ताम् अकुञ्चयस्व अकुञ्चयेथाम् अकुञ्चयध्वम् अकुञ्चये अकुञ्चयावहि अकुञ्चयामहि।
विधिलिङ्गि परस्मैपदपक्षे कुंशयेत् कुंशयेतां कुंशयेयुः कुंशयेः कुंशयेतं कुंशयेत कुंशयेयं कुंशयेव कुंशयेम। आत्मनेपदपक्षे कुंशयेत कुंशयेयातां कुंशयेरन् कुंशयेथाः कुंशयेयाथां कुंशयेध्वं कुंशयेय कुंशयेवहि कुंशयेमहि। ततः तत्र आशीलिङ्गि परस्मैपदपक्षे कुंशात् कुंशास्तां कुंशासुः कुंशाः कुंशास्तं कुंशास्त कुंशासं कुंशास्व कुंशास्म। आत्मनेपदपक्षे कुंशयीशीष्ट कुंशयीषीयास्तां कुंशयीषीरन् कुंशयीशीष्ठाः कुंशयीषीयास्थां कुंशयीषीढ्वं कुंशयीषीय कुंशयीषीवहि कुंशयीषीमहि। लुङि परस्मैपदपक्षे अचुकुंशत् अचुकुंशताम् अचुकुंशन् अचुकुंशः अचुकुंशतम् अचुकुंशत अचुकुंशम् अचुकुंशाव अचुकुंशाम। आत्मनेपदपक्षे अचुकुंशत अचुकुंशेताम् अचुकुंशन्त अचुकुंशथाः अचुकुंशेथाम् अचुकुंशध्वम् अचुकुंशे अचुकुंशावहि अचुकुंशामहि। लृङि परस्मैपदपक्षे अकुंशयिष्यत् अकुंशयिष्यताम् अकुंशयिष्यन् अकुंशयिष्यः अकुंशयिष्यतम् अकुंशयिष्यत अकुंशयिष्यम् अकुंशयिष्याव अकुंशयिष्याम। आत्मनेपदपक्षे अकुंशयिष्यत अकुंशयिष्येताम् अकुंशयिष्यन्त अकुंशयिष्यथाः अकुंशयिष्येथाम् अकुंशयिष्यध्वम् अकुंशयिष्ये अकुंशयिष्यावहि अकुंशयिष्यामहि। तत्र णिजभावपक्षे कुंशति कुंशतः कुंशन्ति कुंशसि कुंशत्थः कुंशथः कुंशामि कुंशावः कुंशामः इति लटि लिटि चुकुंश चुकुंशतुः चुकुंशुः चुकुंशिथ चुकुंशथुः चुकुंश चुकुंश चुकुंशिव चुकुंशिम। लुटि कुंशिता कुंशितारो कुंशितारः कुंशितासि कुंशितास्थः कुंशितास्थ कुंशितास्मि कुंशितास्वः कुंशितास्मः। तदनन्तरं लकारः भवति लृट् कुंशिष्यति कुंशिष्यतः कुंशिष्यन्ति कुंशिष्यसि कुंशिष्यथः कुंशिष्यथ कुंशिष्यामि कुंशिष्यावः कुंशिष्यामः। लोट् लकारे कुंशतु कुंशतात् कुंशतां कुंशन्तु कुंशकुंशतात् कुंशतं कुंशत कुंशानि कुंशाव कुंशाम। ततः लङ् लकारे अकुंशत् अकुंशताम् अकुंशन् अकुंशः अकुंशतम् अकुंशत अकुंशम् अकुंशाव अकुंशाम। ततः विधिलिङ् लकारे कुंशेत् कुंशेतां कुंशेयुः कुंशेः कुंशेतं कुंशेत कुंशेयं कुंशेव कुंशेम। आशीलिङ् लकारे कुंशात् कुंशास्तां कुंशासुः कुंशाः कुंशास्तं कुंशास्त कुंशासं कुंशास्व कुंशास्म। लुङ् लकारे अकुंशीत् अकुंशिष्टाम् अकुंशिषुः अकुंशीः अकुंशिष्टम् अकुंशिष्ट अकुंशिषम् अकुंशिष्व अकुंशिष्म। तदनन्तरं लृङ् लकारे अकुंशिष्यत् अकुंशिष्यताम् अकुंशिष्यन् अकुंशिष्यः अकुंशिष्यतम् अकुंशिष्यत अकुंशिष्यम् अकुंशिष्याव अकुंशिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः दृश्यते घट इति। अयम् इदित् नास्ति, अतः अत्र णिचि उपधः वृद्धौ च घाटि इति धातुः भवति ण्यन्तः। अस्य लटि परस्मैपदपक्षे घाटयति घाटयतः घाटयन्ति घाटयसि घाटयथः घाटयथ घाटयामि घाटयावः घाटयामः। आत्मनेपदपक्षे घाटयते घाटयेते घाटयन्ते घाटयसे घाटयेथे घाटयध्वे घाटये घाटयावहे घाटयामहे। लिटि परस्मैपदपक्षे घाटयाञ्चकार घाटयाञ्चक्रतुः घाटयाञ्चक्रुः घाटयाञ्चकर्थ घाटयाञ्चक्रतुः घाटयाञ्चक्र घाटयाञ्चकार घाटयाञ्चकर घाटयाञ्चक्रुव घाटयाञ्चक्रुम। ततः लिटि भुवि भुवि लिटि घाटयां बभूव घाटयां बभूवतुः घाटयां बभूवुः घाटयां बभूविध घाटयां बभूवथुः घाटयां बभूव घाटयां बभूव घाटयां बभूविव घाटयां बभूविम। असि लिटि घाटयामास घाटयामासतुः घाटयामासुः घाटयामासिथ घाटयामासथुः घाटयामास घाटयामास घाटयामासिव घाटयामासिम। ततः
आत्मनेपदपक्षे घाटयाञ्चक्रे घाटयाञ्चक्राते घाटयाञ्चक्रिरे घाटयाञ्चकृषे घाटयाञ्चक्राथे घाटयाञ्चक्रिढ्वे घाटयाञ्चक्रे घाटयाञ्चकृपहे घाटयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे घाटयिता घाटयितारौ घाटयितारः घाटयितासि घाटयितास्थः घाटयितास्थ घाटयितास्मि घाटयितास्वः घाटयितास्मः। ततः आत्मनेपदपक्षे घाटयिता घाटयितारौ घाटयितारः घाटयितासे घाटयितासाथे घाटयिताध्वे घाटयिताहे घाटयितास्वहे घाटयितास्महे। ततः लृटि परस्मैपदपक्षे घाटयिष्यति घाटयिष्यतः घाटयिष्यन्ति घाटयिष्यसि घाटयिष्यथः घाटयिष्यथः घाटयिष्यामि घाटयिष्यावः घाटयिष्यामः। आत्मनेपदपक्षे घाटयिष्यते घाटयिष्येते घाटयिष्यन्ते घाटयिष्यसे घाटयिष्येथे घाटयिष्यद्वे घाटयिष्ये घाटयिष्यावहे घाटयिष्यामहे। लोटि परस्मैपदपक्षे घाटयतु घाटयतात् घाटयतां घाटयन्तु घाटय घाटयतात् घाटयतं घाटयत घाटयानि घाटयाव घाटयाम। आत्मनेपदपक्षे घाटयतां घाटयेतां घाटयन्तां घाटयस्व घाटयेथां घाटयध्वं घाटयै घाटयावहै घाटयामहै। लङि परस्मैपदपक्षे अघाटयत् अघाटयताम् अघाटयन् अघाटयः अघाटयतम् अघाटयत अघाटयम् अघाटयाव अघाटयाम। आत्मनेपदपक्षे अघाटयता अघाटयेताम् अघाटयन्त अघाटयथाः अघाटयेथाम् अघाटयध्वम् अघाटये अघाटयावहि अघाटयामहि। विधिलिङि परस्मैपदपक्षे घाटयेत् घाटयेतां घाटयेयुः घाटयेः घाटयेतं घाटयेत घाटयेयं घाटयेव घाटयेम। आत्मनेपदपक्षे घाटयेत घाटयेयातां घाटयेरन् घाटयेथाः घाटयेयाथां घाटयेध्वं घाटयेय घाटयेवहि घाटयेमहि। आशीर्लिङि परस्मैपदपक्षे घाट्यात् घाट्यास्तां घाट्यासुः घाट्याः घाट्यास्तं घाट्यास्त घाट्यासं घाट्यास्व घाट्यास्म। आत्मनेपदपक्षे घाटयीषीष्ट घाटयीषीयास्तां घाटयीषीरन् घाटयीषीष्ठाः घाटयीषीयास्थां घाटयीषीध्वं घाटयीषीय घाटयीषीवहि घाटयीषीमहि। ततः लुङि परस्मैपदपक्षे अजीघटत् अजीघटताम् अजीघटन् अजीघटः अजीघटतम् अजीघटत अजीघटम् अजीघटाव अजीघटाम। आत्मनेपदपक्षे अजीघटत अजीघटेताम् अजीघटन्त अजीघटथाः अजीघटेथाम् अजीघटध्वम् अजीघटे अजीघटावहि अजीघटामहि। लृङि परस्मैपदपक्षे अघाटयिष्यत् अघाटयिष्यताम् अघाटयिष्यन् अघाटयिष्यः अघाटयिष्यतम् अघाटयिष्यत अघाटयिष्यम् अघाटयिष्याव अघाटयिष्याम। आत्मनेपदपक्षे अघाटयिष्यत अघाटयिष्येताम् अघाटयिष्यन्त अघाटयिष्यथाः अघाटयिष्येथाम् अघाटयिष्यध्वम् अघाटयिष्ये अघाटयिष्यावहि अघाटयिष्यामहि इति अत्र इमानि रूपाणि भवन्ति। अग्रिमः धातुः दृश्यते घटि इति। अयम् इदित् भवति, अतः अस्य वयं रूपाणि वदामः। अत्र णिचि नुमि घण्टि इति धातुः सिद्ध्यति। तस्य तत्र लटि परस्मैपदपक्षे णिच् पक्षे च घण्टयति घण्टयतः घण्टयन्ति घण्टयसि घण्टयथः घण्टयथ घण्टयामि घण्टयावः घण्टयामः। आत्मनेपदपक्षे घण्टयते घण्टयेते घण्टयन्ते घण्टयसे घण्टयेथे घण्टयध्वे घण्टये घण्टयावहे घण्टयामहे। तदनन्तरं लिटि परस्मैपदपक्षे घण्टयाञ्चकार घण्टयाञ्चक्रतुः घण्टयाञ्चक्रुः घण्टयाञ्चकर्थ घण्टयाञ्चक्रतुः घण्टयाञ्चक्र घण्टयाञ्चकार घण्टयाञ्चकर घण्टयाञ्चक्रुव घण्टयाञ्चक्रुम। ततः भुवि लिटि तत्र घण्टयां बभूव घण्टयां बभूवतुः घण्टयां बभूवुः घण्टयां बभूविथ घण्टयां बभूवथुः घण्टयां बभूव घण्टयां बभूव घण्टयां बभूविव घण्टयां बभूविम। असिलिटि घण्टयामास घण्टयामासतुः घण्टयामास्सुः घण्टयामासिथ घण्टयामासथुः घण्टयामास घण्टयामास घण्टयामासिव घण्टयामासिम।
आत्मनेपदपक्षे घण्टयाञ्चक्रे घण्टयाञ्चक्राते घण्टयाञ्चक्रिरे घण्टयाञ्चकृषे घण्टयाञ्चक्राथे घण्टयाञ्चकृड्वे घण्टयाञ्चक्रे घण्टयाञ्चकृवहे घण्टयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे घण्टयिता घण्टयितारौ घण्टयितारः घण्टयितासि घण्टयितास्थः घण्टयितास्थ घण्टयितास्मि घण्टयितास्वः घण्टयितास्मः। आत्मनेपदपक्षे घण्टयिता घण्टयितारौ घण्टयितारः घण्टयितासे घण्टयितासाथे घण्टयिताध्वे घण्टयिताहे घण्टयितास्वहे घण्टयितास्महे। लृटि परस्मैपदपक्षे घण्टयिष्यति घण्टयिष्यतः घण्टयिष्यन्ति घण्टयिष्यसि घण्टयिष्यथः घण्टयिष्यथ घण्टयिष्यामि घण्टयिष्यावः घण्टयिष्यामः। आत्मनेपदपक्षे घण्टयिष्यते घण्टयिष्येते घण्टयिष्यन्ते घण्टयिष्यसे घण्टयिष्येथे घण्टयिष्यद्वे घण्टयिष्ये घण्टयिष्यावहे घण्टयिष्यामहे। ततः लोटि परस्मैपदपक्षे घण्टयतु घण्टयतात् घण्टयतां घण्टयन्तु घण्टय घण्टयतात् घण्टयतं घण्टयत घण्टयानि घण्टयाव घण्टयाम। आत्मनेपदपक्षे घण्टयतां घण्टयेतां घण्टयन्तां घण्टयस्व घण्टयेथां घण्टयध्वं घण्टयै घण्टयावहै घण्टयामहै। लङि परस्मैपदपक्षे अघण्टयत् अघण्टयताम् अघण्टयन् अघण्टयः अघण्टयतम् अघण्टयत अघण्टयम् अघण्टयाव अघण्टयाम। आत्मनेपदपक्षे अघण्टयत अघण्टयेताम् अघण्टयन्त अघण्टयथाः अघण्टयेथाम् अघण्टयध्वम् अघण्टये अघण्टयावहि अघण्टयामहि। विधिलिङ्गि परस्मैपदपक्षे घण्टयेत् घण्टयेतां घण्टयेयुः घण्टयेः घण्टयेतं घण्टयेत घण्टयेयं घण्टयेव घण्टयेम। आत्मनेपदपक्षे घण्टयेत घण्टयेयातां घण्टयेरन् घण्टयेथाः घण्टयेयाथां घण्टयेध्वं घण्टयेय घण्टयेवहि घण्टयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे घण्ट्यात् घण्ट्यास्तां घण्ट्यासुः घण्ट्याः घण्ट्यास्तं घण्ट्यास्ता घण्ट्यासं घण्ट्यास्व घण्ट्यास्म। आत्मनेपदपक्षे घण्टयिषीष्ट घण्टयिषीयास्तां घण्टयिषीरन् घण्टयिषीष्ठाः घण्टयिषीयास्थां घण्टयिषीड्वं घण्टयिषीय घण्टयिषीवहि घण्टयिषीमहि। ततः लुङि परस्मैपदपक्षे अजघण्टत् अजघण्टताम् अजघण्टन् अजघण्टः अजघण्टतम् अजघण्टत अजघण्टम् अजघण्टाव अजघण्टाम। आत्मनेपदपक्षे अजघण्टत अजघण्टेताम् अजघण्टन्त अजघण्टथाः अजघण्टेथाम् अजघण्टध्वम् अजघण्टे अजघण्टावहि अजघण्टामहि। ततः लृङि परस्मैपदपक्षे अघण्टयिष्यत् अघण्टयिष्यताम् अघण्टयिष्यन् अघण्टयिष्यः अघण्टयिष्यतम् अघण्टयिष्यत अघण्टयिष्यम् अघण्टयिष्याव अघण्टयिष्याम। आत्मनेपदपक्षे अघण्टयिष्यत अघण्टयिष्येताम् अघण्टयिष्यन्त अघण्टयिष्यथाः अघण्टयिष्येथाम् अघण्टयिष्यध्वम् अघण्टयिष्ये अघण्टयिष्यावहि अघण्टयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः अस्ति ब्रूहि इति। नैव आदौ घटि इत्येतस्य णिजभावपक्षे अपि रूपाणि वक्तव्यानि सन्ति। यतोहि अयं धातुः इदित् अस्ति। इदित् करणञ्च णिजः पाक्षिकत्वे लिङ्गम् अस्तु। अतः अधुना घण्टति घण्टतः घण्टन्ति घण्टसि घण्टथः घण्टथः घण्टामि घण्टावः घण्टामः इति लटि लिटि। तत्र जघण्ट जघण्टतुः जघण्टुः जघण्टिथ जघण्टथुः जघण्ट जघण्ट जघण्टिव जघण्टिम। समीचीनं। तदनन्तरं आत्मने नैव अग्रे लकारः भवति लुट् घण्टिता घण्टितारौ घण्टितारः घण्टितासि घण्टितास्थः घण्टितास्थः घण्टितास्मि घण्टितास्वः घण्टितास्मः लृट् घण्टिष्यति घण्टिष्यतः घण्टिष्यन्ति घण्टिष्यसि घण्टिष्यथः घण्टिष्यथ घण्टिष्यामि घण्टिष्यावः घण्टिष्यामः लोट् घण्टतु घण्टतात् घण्टतां घण्टन्तु घण्टघण्टतात् घण्टतं घण्टत घण्टानि घण्टाव घण्टाम। लङ् अघण्टत् अघण्टताम् अघण्टन् अघण्टः अघण्टतम् अघण्टत अघण्टम् अघण्टाव अघण्टाम। विधिलिङ् घण्टेत् घण्टेतां घण्टेयुः घण्टेः घण्टेतं घण्टेत घण्टेयं घण्टेव घण्टेम। आशिलिङ् घण्ट्यात् घण्ट्यास्तां घण्ट्यासुः घण्ट्याः घण्ट्यास्तं घण्ट्यास्ता घण्ट्यासं घण्ट्यास्व घण्ट्यास्म।
लुङ् अघण्टीत् अघण्टिष्टाम् अघण्टिषुः अघण्टीः अघण्टिष्टम् अघण्टिष्टा अघण्टिषम् अघण्टिष्व अघण्टिष्म लृङि अघण्टिष्यत् अघण्टिष्यताम् अघण्टिष्यन् अघण्टिष्यः अघण्टिष्यतम् अघण्टिष्यत अघण्टिष्यम् अघण्टिष्याव अघण्टिष्याम इति इमानि रूपाणि घटि इति भाषार्थकस्य धातोः भवन्ति। अग्रे धातुः दृश्यते ब्रूहि इति। अस्य रूपाणि अधुना वदामः। अत्र णिचि नुमि बृंहि इति धातुः सम्पद्यते। अस्य लटि परस्मैपदपक्षे बृंहयति बृंहयतः बृंहयन्ति बृंहयसि बृंहयथः बृंहयथ बृंहयामि बृंहयावः बृंहयामः। आत्मनेपदपक्षे बृंहयते बृंहयेते बृंहयन्ते बृंहयसे बृंहयेथे बृंहयध्वे बृंहये बृंहयावहे बृंहयामहे। लिटि परस्मैपदपक्षे बृंहयाञ्चकार बृंहयाञ्चक्रतुः बृंहयाञ्चक्रुः बृंहयाञ्चकर्थ बृंहयाञ्चक्रतुः बृंहयाञ्चक्र बृंहयाञ्चकार बृंहयाञ्चकर बृंहयाञ्चक्रुव बृंहयाञ्चकृम। भुवि लिटि बृंहयां बभूव बृंहयां बभूवतुः बृंहयां बभूवुः बृंहयां बभूविथ बृंहयां बभूवथुः बृंहयां बभूव बृंहयां बभूव बृंहयां बभूविव बृंहयां बभूविम। ततः असि लिटि बृंहयामास बृंहयामासतुः बृंहयामासुः बृंहयामासिथ बृंहयामासथुः बृंहयामास बृंहयामास बृंहयामासिव बृंहयामासिम। आत्मनेपदपक्षे बृंहयाञ्चक्रे बृंहयाञ्चक्राते बृंहयाञ्चक्रिरे बृंहयाञ्चक्रुषे बृंहयाञ्चक्राथे बृंहयाञ्चक्रुध्वे बृंहयाञ्चक्रे बृंहयाञ्चक्रुवहे बृंहयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे बृंहयिता बृंहयितारु बृंहयितारः बृंहयितासि बृंहयितास्थः बृंहयितास्थ बृंहयितास्मि बृंहयितास्वः बृंहयितास्मः। ततः आत्मनेपदपक्षे बृंहयिता बृंहयितारौ बृंहयितारः बृंहयितासे बृंहयितासाथे बृंहयिताध्वे बृंहयिताहे बृंहयितास्वहे बृंहयितास्महे। लृटि परस्मैपदपक्षे बृंहयिष्यति बृंहयिष्यतः बृंहयिष्यन्ति बृंहयिष्यसि बृंहयिष्यथः बृंहयिष्यथ बृंहयिष्यामि बृंहयिष्यावः ब्रह्मयिष्यामः। आत्मनेपदपक्षे ब्रह्मयिष्यते ब्रह्मयिष्येते ब्रह्मयिष्यन्ते ब्रह्मयिष्यसे ब्रह्मयिष्येथे ब्रह्मयिष्यध्वे ब्रह्मयिष्ये ब्रह्मयिष्यावहे ब्रह्मयिष्यामहे। लोटि परस्मैपदपक्षे बृंहयतु बृंहयतात् बृंहयतां बृंहयन्तु बृंहयथाः नैव बृंहय बृंहयतात् बृंहयतं बृंहयत बृंहयाणि बृंहयाव बृंहयाम। आत्मनेपदपक्षे बृंहयतां बृंहयेतां बृंहयन्तां बृंहयस्व बृंहयेथां बृंहयध्वं बृंहयै बृंहयावहै बृंहयामहै। ततः लङि परस्मैपदपक्षे अबृंहयत् अबृंहयताम् अबृंहयन् अबृंहयः अबृंहयतम् अबृंहयत अबृंहयम् अबृंहयाव अबृंहयाम। आत्मनेपदपक्षे अबृंहयत अबृंहयेताम् अबृंहयन्त अबृंहयथाः अबृंहयथा अबृंहयेथाम् अबृंहयध्वम् अबृंहये अबृंहयावहि अबृंहयामहि। विधिलिङ्गि परस्मैपदपक्षे बृंहयेत् बृंहयेतां बृंहयेयुः बृंहयेः बृंहयेतं बृंहयेत बृंहयेयं बृंहयेव बृंहयेम। आत्मनेपदपक्षे बृंहयेत बृंहयेयातां बृंहयेरन् बृंहयेथाः बृंहयेयाथां बृंहयेध्वं बृंहयेय बृंहयेवहि ब्रह्मयेमहि। ततः आशीर्लिङ्गे परस्मैपदपक्षे बृंहयात् बृंहयास्तां बृंहयासुः बृंहयाः बृंहयास्तं बृंहयास्त बृंहयासं बृंहयास्व बृंहयास्म। आत्मनेपदपक्षे बृंहयिषीष्ट बृंहयिषीयास्तां बृंहयिषीरन् बृंहयिषीय बृंहयिषीष्ठाः बृंहयिषीयास्थां बृंहयिषीढ्वं बृंहयिषीय बृंहयिषीवहि ब्रह्मयिषीमहि। तदनन्तरं लुङि परस्मैपदपक्षे तत्र अवबृंहत् अवबृंहताम् अवबृंहन् अवबृंहः अवबृंहतम् अवबृंहत अवबृंहम् अवबृंहाव अवबृंहाम। आत्मनेपदपक्षे लुङि अवबृंहत अवबृंहेताम् अवबृंहन्त अवबृंहथाः अवबृंहेथाम् अवबृंहध्वम् अवबृंहे अवबृंहावहि अवबृंहामहि।
आशीलिङ्गि परस्मैपदपक्षे अब्रंहयिष्यत् अब्रंहयिष्यताम् अब्रंहयिष्यन् अब्रंहयिष्यः अब्रंहयिष्यतम् अब्रंहयिष्यत अब्रंहयिष्यम् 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 अब्रंहयिष्याव अब्रंहयिष्याम। आत्मनेपदपक्षे अब्रंहयिष्यत अब्रंहयिष्येताम् अब्रंहयिष्यध्वम् नैव अब्रह्मयिष्यन्त मध्यमपुरुषे अब्रह्मयिष्य अब्रह्मयिष्यतम् अब्रह्मयिष्यत अब्रह्मयिष्यम् नैव मध्यमपुरुषे अब्रह्मयिष्यथाः अब्रह्मयिष्येथाम् अब्रह्मयिष्यध्वम् अब्रह्मयिष्ये अब्रह्मयिष्यावहि अब्रह्मयिष्यामहि इति णिच् पक्षे रूपाणि णिजभावपक्षे अपि रूपाणि अत्र भवन्ति। तत्र लटि बृंहति बृंहतः बृंहन्ति बृंहसि बृंहथः ब्रह्मथ बृंहामि ब्रह्मावः बृंहामः। लिटि बभृंह बभृंहतुः बभृंहुः बभृंहिथ बभृंहथुः बभृंह बभृंह बभृंहिव बभृंहिम इति इमानि अत्र रूपाणि भवन्ति। ततः आशीर्लिङ्गि नैव लृङि परस्मैपदपक्षे क्षन्तव्यः लिटि रूपाणि उक्तानि खलु णिजभावपक्षे। इदानीं लुटि बृंहिता बृंहितारो बृंहितारः बृंहितासि बृंहितास्थः बृंहितास्थ बृंहितास्मि बृंहितास्वः बृंहितास्मः। लोटि नैव आदौ लृट् बृंहिष्यति बृंहिष्यतः बृंहिष्यन्ति बृंहिष्यसि बृंहिष्यथः बृंहिष्यथ बृंहिष्यामि बृंहिष्यावः बृंहिष्यामः। लोटि बृंहतु बृंहतात् बृंहतां बृंहन्तु बृंह बृंहतात् बृंहतं बृंहत बृंहाणि बृंहाव बृंहाम अणत्वं भविष्यति। तदनन्तरं तत्र लङ्लकारः अबृंहत् अबृंहताम् अबृंहन् अबृंहः अबृंहतम् अबृंहत अबृंहम् अबृंहाव अबृंहाम। तदनन्तरं विधिलिङ्लकारः बृंहेत् बृंहेतां बृंहेयुः बृंहेः बृंहेतं बृंहेत बृंहेत बृंहेयं बृंहेम। आशीलिङ्गकारः बृंह्यात् बृंह्यास्तां बृंह्यासुः बृंह्याः बृंह्यास्तं बृंह्यास्त बृंह्यासं बृंह्यास्व बृंह्यास्म। तदनन्तरं लुङ्लकारः अबृंहीत् अबृंहिष्टाम् अबृंहिषुः अबृंहीः अबृंहिष्टम् अबृंहिष्ट अबृंहिषम् अबृंहिष्व अबृंहिष्म। लृङ्लकारः अबृंहिष्यत् अबृंहिष्यताम् अबृंहिष्यन् अबृंहिष्यः अबृंहिष्यतम् अबृंहिष्यत अबृंहिष्यम् अबृंहिष्याव अबृंहिष्याम इति इमानि रूपाणि अस्य धातोः भवन्ति। अत्र अग्रे धातुः वर्तते बर्ह इति। अस्य रूपाणि आदौ वयं कथयामः। बर्ह इति धातोः णिच् प्रत्ययः यदि क्रियते तर्हि बर्हि इति धातुः भवति। उपधादीर्घस्तु न भवति यतोहि उपधायां तादृशं निमित्तं किमपि नास्ति। किञ्च एषः बर्ह इति धातुः इदित् नास्ति, एषः अनिदितेव अस्ति। अतः णिच् पक्षे एव रूपाणि अत्र भविष्यन्ति, णिजभावपक्षे तु अत्र रूपाणि न भविष्यन्ति। अस्तु, बर्हि इति धातुः सिद्धः। तस्य लटि परस्मैपदपक्षे बर्हयति बर्हयतः बर्हयन्ति बर्हयसि बर्हयथः बर्हयथ बर्हयामि बर्हयावः बर्हयामः। आत्मनेपदपक्षे बर्हयते बर्हयेते बर्हयन्ते बर्हयसे बर्हयेथे बर्हयध्वे बर्हये बर्हयावहे बर्हयामहे। ततः तत्र लिटि परस्मैपदपक्षे बर्हयाञ्चकार बर्हयाञ्चक्रतुः बर्हयाञ्चक्रुः बर्हयाञ्चकर्थ बर्हयाञ्चक्रतुः बर्हयाञ्चक्र बर्हयाञ्चकार बर्हयाञ्चकर बर्हयाञ्चकृव बर्हयाञ्चकृम। भुवि लिटि बर्हयां बभूव बर्हयां बभूवतुः बर्हयां बभूवुः बर्हयां बभूविथ बर्हयां बभूवथुः बर्हयां बभूव बर्हयां बभूव बर्हयां बभूविव बर्हयां बभूविम। असिलिटि बर्हयामास बर्हयामासतुः बर्हयामासुः बर्हयां बभूविथ बर्हयां बभूवथुः बर्हयां बभूव बर्हयां बभूव बर्हयां बभूविव बर्हयां बभूविम। असिलिटि बर्हयामास
मासतुः आम् बर्हया मासुः बर्हया मा सिथ बर्हया मासथुः बर्हया मास बर्हया मासिव बर्हया मासिम तदनन्तरं आत्मनेपदपक्षे बर्हयाञ्चकार बर्हयाञ्चक्रतुः बर्हयाञ्चक्रुः बर्हयाञ्चकर्थ बर्हयाञ्चक्रतुः बर्हयाञ्चक्र बर्हयाञ्चकार बर्हयाञ्चक्र बर्हयाञ्चकृव बर्हयाञ्चकृम ततः लुटि परस्मैपदपक्षे बर्हयिता बर्हयितारो बर्हयितारः बर्हयितासि बर्हयितास्थः बर्हयितास्थ बर्हयितास्मि बर्हयितास्वः बर्हयितास्मः आत्मनेपदपक्षे बर्हयिता बर्हयितारो बर्हयितारः बर्हयितासे बर्हयितासाथे बर्हयिताद्भे बर्हयिताहे बर्हयितास्वहे बर्हयितास्महे ततः लृट्लकारे परस्मैपदपक्षे बर्हयिष्यति बर्हयिष्यतः बर्हयिष्यन्ति बर्हयिष्यसि बर्हयिष्यथः बर्हयिष्यथ बर्हयिष्यामि बर्हयिष्यावः बर्हयिष्यामः आत्मनेपदपक्षे बर्हयिष्यते बर्हयिष्येते बर्हयिष्यन्ते बर्हयिष्यसे बर्हयिष्येथे बर्हयिष्यध्वे बर्हयिष्ये बर्हयिष्यावहे बर्हयिष्यामहे तदनन्तरं तत्र अग्रिमः लकारः भवति लोट् लकारः तस्य परस्मै पदपक्षे बर्हयतु बर्हयतात् बर्हयतां बर्हयन्तु बर्हय बर्हयतात् बर्हयतं बर्हयत बर्हयाणि बर्हयाव बर्हयाम आत्मनेपदपक्षे बर्हयतां बर्हयेतां बर्हयन्तां बर्हयस्व बर्हयेथां बर्हयध्वं बर्हयै बर्हयावहै बर्हयामहै ततः लङ्लकारः परस्मैपदपक्षे अबर्हयत् अबर्हयताम् अबर्हयन् अबर्हयः अबर्हयतम् अबर्हयत अबर्हयम् अबर्हयाव अबर्हयाम आत्मनेपदपक्षे अबर्हयत अबर्हयेताम् अबर्हयन्त अबर्हयथाः अबर्हयेथाम् अबर्हयध्वम् अबर्हये अबर्हयावहि अबर्हयामहि ततः विधिलिङ्गलकारे परस्मैपदपक्षे बर्हयेत् बर्हयेतां बर्हयेयुः बर्हयेः बर्हयेतं बर्हयेत बर्हयेय बर्हयेवहि नैव बर्हयेयं बर्हयेव बर्हयेम आत्मनेपदपक्षे तत्र बर्हयेत बर्हयेयातां बर्हयेरन् बर्हयेथाः बर्हयेयाथां बर्हयेध्वं बर्हयेय बर्हयेवहि बर्हयेमहि इति इमानि रूपाणि भवन्ति तदनन्तरं तत्र आशीर्लिङ्गि परस्मैपदपक्षे बर्ह्यात् बर्ह्यास्तां बर्ह्यासुः बर्ह्याः बर्ह्यास्तं बर्ह्यास्त बर्ह्यासं बर्ह्यास्व बर्ह्यास्म आत्मनेपदपक्षे बर्हयिषीष्ट बर्हयिषीय बर्हयिषीयास्तां बर्हयिषीरन् बर्हयिषीष्ठाः बर्हयिषीयास्थां बर्हयिषीढ्वं बर्हयिषीय बर्हयिषीवहि बर्हयिषीमहि ततः तत्र लुङि परस्मैपदपक्षे अबबर्हत् अबबर्हताम् अबबर्हन् अबबर्हः अबबर्हत अबबर्हः अबबर्हतम् अबबर्हत अबबर्हम् अबबर्हाव अबबर्हाम आत्मनेपदपक्षे अबबर्हताम् अबबर्हेताम् अबबर्हन्ताम् अबबर्हथाः अबबर्हेथाम् अबबर्हध्वम् अबबर्हे नैव पुनः वदामि आत्मनेपदपक्षे अबबर्हता अबबर्हेताम् अबबर्हन्त अबबर्हथाः अबबर्हेथाम् अबबर्हध्वम् अबबर्हे अबबर्हावहि अबबर्हामहि लृङि परस्मैपदपक्षे अबर्हयिष्यत् अबर्हयिष्यताम् अबर्हयिष्यन् अबर्हयिष्यः अबर्हयिष्यतम् अबर्हयिष्यत अबर्हयिष्यम् अबर्हयिष्याव अबर्हयिष्याम इति इमानि अत्र रूपाणि भवन्ति नैव आत्मनेपदपक्षे अपि अवशिष्यन्ते खलु अबर्हयिष्यत अबर्हयिष्येताम् अबर्हयिष्यन्त अबर्हयिष्यथाः अबर्हयिष्येथाम् अबर्हयिष्यध्वम् अबर्हयिष्ये अबर्हयिष्यावहि अबर्हयिष्यामहि इति इमानि रूपाणि अस्य बर्ह इति धातोः भवन्ति अग्रे धातुः दृश्यते भाषार्थकेषु वल्ह इति अत्र णिचि तत्र ण्यन्तः एषः वल्हि इति धातुः भवति अतः अत्र लटि परस्मैपदपक्षे आम्
वल्हयति वल्हयतः वल्हयन्ति वल्हयसि वल्हयर्थः वल्हयथ वल्हयामि वल्हयावः वल्हयामः। आत्मनेपदपक्षे वल्हयते वल्हयेते वल्हयन्ते वल्हयसे वल्हयेथे वल्हयध्वे वल्हये वल्हयावहे वल्हयामहे। लीटि परस्मैपदपक्षे वल्हयाञ्चकार वल्हयाञ्चक्रतुः वल्हयाञ्चक्रुः वल्हयाञ्चकर्थ वल्हयाञ्चक्रतुः वल्हयाञ्चक्र वल्हयाञ्चकार वल्हयाञ्चक्र वल्हयाञ्चकृव वल्हयाञ्चकृम। भुवि लिटि वल्हयां बभूव वल्हयां बभूवतुः वल्हयां बभूवुः वल्हयां बभूविथ वल्हयां बभूवथुः वल्हयां बभूव वल्हयां बभूव वल्हयां बभूविव वल्हयां बभूविम। असि लिटि वल्हयामास वल्हयामासतुः वल्हयामासुः वल्हयामासिथ वल्हयामासथुः वल्हयामास वल्हयामास वल्हयामासिव वल्हयामासिम। ततः लुटि नैव लिटि आत्मनेपदपक्षे वल्हयाञ्चक्रे वल्हयाञ्चक्राते वल्हयाञ्चक्रे चक्रिरे वल्हयाञ्चकृषे वल्हयाञ्चक्राथे वल्हयाञ्चक्रिड्वे वल्हयाञ्चक्रे वल्हयाञ्चकृवहे वल्हयाञ्चकृमहे। लुटि परस्मैपदपक्षे वल्हयिता वल्हयितारौ वल्हयितारः वल्हयितासि वल्हयितास्थः वल्हयितास्था वल्हयितास्मि वल्हयितास्वः वल्हयितास्मः। ततः आत्मनेपदपक्षे वल्हयिता वल्हयितारौ वल्हयितारौ वल्हयितारः वल्हयितासे वल्हयितासाथे वल्हयिताध्वे वल्हयिताहे वल्हयितास्वहे वल्हयितास्महे। लृटि परस्मैपदपक्षे वल्हयिष्यति वल्हयिष्यतः वल्हयिष्यन्ति वल्हयिष्यसि वल्हयिष्यत्थः वल्हयिष्यथ वल्हयिष्यामि वल्हयिष्यावः वल्हयिष्यामः। आत्मनेपदपक्षे वल्हयिष्यते वल्हयिष्येते वल्हयिष्यन्ते वल्हयिष्यसे वल्हयिष्येथे वल्हयिष्यध्वे वल्हयिष्ये वल्हयिष्यावहे वल्हयिष्यामहे। लोटि परस्मैपदपक्षे वल्हयतु वल्हयतात् वल्हयतां वल्हयन्तु वल्हय वल्हयतात् वल्हयतं वल्हयत वल्हयानि वल्हयाव वल्हयाम। आत्मनेपदपक्षे वल्हयतां वल्हयेतां वल्हयन्तां वल्हयस्व वल्हयेथां वल्हयध्वं वल्हयै वल्हयावहै वल्हयामहै। ततः लङि परस्मैपदपक्षे अवल्हयत् अवल्हयताम् अवल्हयन् अवल्हयः अवल्हयतम् अवल्हयत अवल्हयम् अवल्हयाव अवल्हयाम। आत्मनेपदपक्षे अवल्हयत अवल्हयेताम् अवल्हयन्त अवल्हयथाः अवल्हयेथाम् अवल्हयध्वम् अवल्हये अवल्हयावहि अवल्हयामहि। विधिलिङ्गि परस्मैपदपक्षे वल्हयेत् वल्हयेतां वल्हयेयुः वल्हयेः वल्हयेतं वल्हयेत वल्हयेयं वल्हयेव वल्हयेम। आत्मनेपदपक्षे वल्हयेत वल्हयेयातां वल्हयेरन् वल्हयेथाः वल्हयेयाथां वल्हयेध्वं वल्हयेय वल्हयेवहि वल्हयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे वल्ह्यात् वल्ह्यास्तां वल्ह्यासुः वल्ह्याः वल्ह्यास्तं वल्ह्यास्त वल्ह्यासं वल्ह्यास्व वल्ह्यास्म। आत्मनेपदपक्षे वल्हयिषीष्ट वल्हयिषीयास्तां वल्हयिषीरन् वल्हयिषीष्ठाः वल्हयिषीयास्थां वल्हयिषीढ्वं वल्हयिषीय वल्हयिषीवहि वल्हयिषीमहि। ततः लङि परस्मैपदपक्षे नैव लुङि परस्मैपदपक्षे अववल्हत् अववल्हताम् अववल्हन् अववल्हः अववल्हतम् अववल्हता अववल्हम् अववल्हाव अववल्हाम। आत्मनेपदपक्षे अववल्हत अववल्हेताम् अववल्हन्त अववल्हथाः अववल्हेथाम् अववल्हध्वम् अववल्हे अववल्हावहि अववल्हामहि। लृङि परस्मैपदपक्षे अवल्हयिष्यत् अवल्हयिष्यताम् अवल्हयिष्यन् अवल्हयिष्यः अवल्हयिष्यतम् अवल्हयिष्यत अवल्हयिष्यम् अवल्हयिष्याव अवल्हयिष्याम। आत्मनेपदपक्षे अवल्हयिष्यत अवल्हयिष्येताम् अवल्हयिष्यन्त अवल्हयिष्यथाः अवल्हयिष्येथाम् अवल्हयिष्यध्वम् अवल्हयिष्ये अवल्हयिष्यावहि अवल्हयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः अस्ति गुप इति। णिचि लघुपदगुणे च सति अयं धातुः भवति गोपि इति। अस्य लटि परस्मैपदपक्षे गोपयति गोपयतः गोपयन्ति गोपयसि गोपयथः गोपयथ गोपयामि गोपयावः गोपयामः। आत्मनेपदपक्षे
गोपयते गोपयेते गोपयन्ते गोपयसे गोपयेथे गोपयध्वे गोपये गोपयावहे गोपयामहे इति लटः रूपाणि भवन्ति। लिटि परस्मैपदपक्षे गोपयाञ्चकार गोपयाञ्चक्रतुः गोपयाञ्चक्रुः गोपयाञ्चकर्थ गोपयाञ्चक्रतुः गोपयाञ्चक्र गोपयाञ्चकार गोपयाञ्चक्र गोपयाञ्चकृव गोपयाञ्चकृम। भुवि लिटि गोपयां बभूव गोपयां बभूवतुः गोपयां बभूवुः गोपयां बभूविथ गोपयां बभूवथुः गोपयां बभूव गोपयां बभूव गोपयां बभूविव गोपयां बभूविम। असि लिटि गोपयामास गोपयामासतुः गोपयामासुः गोपयामासिथ गोपयामासथुः गोपयामास गोपयामास गोपयामासिव गोपयामासिम। तदनन्तरं आत्मनेपदपक्षे गोपयाञ्चक्रे गोपयाञ्चक्राते गोपयाञ्चक्रिरे गोपयाञ्चकृषे गोपयाञ्चक्राथे गोपयाञ्चकृड्ढे गोपयाञ्चक्रे गोपयाञ्चकृवहे गोपयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे गोपयिता गोपयितारौ गोपयितारः गोपयितासि गोपयितास्थः गोपयितास्थ गोपयितास्मि गोपयितास्वः गोपयितास्मः। आत्मनेपदपक्षे गोपयिता गोपयितारौ गोपयितारः गोपयितासे गोपयितासाथे गोपयिताध्वे गोपयिताहे गोपयितास्वहे गोपयितास्महे। लृटि परस्मैपदपक्षे गोपयिष्यति गोपयिष्यतः गोपयिष्यन्ति गोपयिष्यसि गोपयिष्यथः गोपयिष्यथ गोपयिष्यामि गोपयिष्यावः गोपयिष्यामः। आत्मनेपदपक्षे गोपयिष्यते गोपयिष्येते गोपयिष्यन्ते गोपयिष्यसे गोपयिष्येथे गोपयिष्यध्वे गोपयिष्ये गोपयिष्यावहे गोपयिष्यामहे। लुटि परस्मैपदपक्षे गोपयतु गोपयतात् गोपयतां गोपयतात् गोपयतां गोपयेतात् गोपयेतं गोपयेत गोपयेयं नैव मध्यमपुरुषे गोपयस्व गोपयेथां गोपयध्वं गोपयै गोपयावहै गोपयामहै इति लोटि। लङि परस्मैपदपक्षे अगोपयत् अगोपयताम् अगोपयन् अगोपयः अगोपयतम् अगोपयत अगोपयम् अगोपयाव अगोपयाम। आत्मनेपदपक्षे अगोपयता अगोपयेताम् अगोपयन्त अगोपयथाः अगोपयेथाम् अगोपयध्वम् अगोपये अगोपयावहि अगोपयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे गोपयेत् गोपयेतां गोपयेयुः गोपयेः गोपयेतं गोपयेत गोपयेयं गोपयेव गोपयेम। आत्मनेपदपक्षे गोपयेत् गोपयेत गोपयेयातां गोपयेरन् गोपयेथाः गोपयेयाथां गोपयेध्वं गोपयेय गोपयेवहि गोपयेमहि। आशीलिङ्गि परस्मैपदपक्षे गोप्यात् गोप्यास्तां गोप्यासुः गोप्याः गोप्यास्तं गोप्यास्ता गोप्यासं गोप्यास्व गोप्यास्म। आत्मनेपदपक्षे गोपयीशीष्ठ गोपयीशीयास्तां गोपयीशीरन् गोपयीशीष्ठाः गोपयीशीयास्तां गोपयीशीढ्वं गोपयीशीय गोपयीशीवहि गोपयीशीमहि। लुङि अजूगुपत् अजूगुपताम् अजूगुपन् अजूगुपः अजूगुपतम् अजूगुपता अजूगुपम् अजूगुपाव अजूगुपाम। आत्मनेपदपक्षे अजूगुपता अजूगुपेताम् अजूगुपन्त अजूगुपथाः अजूगुपेथाम् अजूगुपध्वम् अजूगुपे अजूगुपावहि अजूगुपामहि। ततः अग्रे लृङः परस्मैपदपक्षे अगोपयिष्यत् अगोपयिष्यताम् अगोपयिष्यन् अगोपयिष्यः अगोपयिष्यतम् अगोपयिष्यत अगोपयिष्यम् अगोपयिष्याव अगोपयिष्याम। आत्मनेपदपक्षे अगोपयिष्यत अगोपयिष्येताम् अगोपयिष्यन्त अगोपयिष्यथाः अगोपयिष्येथाम् अगोपयिष्यध्वम् अगोपयिष्ये अगोपयिष्यावहि अगोपयिष्यामहि इति एतावन्ति रूपाणि एतद्धातुगतानि भवन्ति। अग्रे धातुः वर्तते धूप इति धातुः। कः धातुः? धूप। अस्य लिटि तत्र लिटि णिचि क्षन्तव्यः णिचि उपधः वृद्धौ च धू नैव उपधः वृद्धिप्रसङ्गः तु अत्र नास्ति एव धूपि इति धातुः भवति। सम्यक्। अतः अस्य रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे धूपयति धूपयतः धूपयन्ति
धूपयसि धूपयथः धूपयथ धूपयामि धूपयावः धूपयामः आत्मनेपदपक्षे धूपयते धूपयेते धूपयेते धूपयन्ते धूपयसे धूपयेथे धूपयध्वे धूपये धूपयावहे धूपयामहे लिटिपरस्मैपदपक्षे धूपयाञ्चकार धूपयाञ्चक्रतुः धूपयाञ्चक्रुः धूपयाञ्चकर्थ धूपयाञ्चक्रतुः धूपयाञ्चक्र धूपयाञ्चकार धूपयाञ्चकृव धूपयाञ्चकार धूपयाञ्चक्र धूपयाञ्चकृव धूपयाञ्चकृम भुविलिटि धूपयां बभूव धूपयां बभूवतुः धूपयां बभूवुः धूपयां बभूविथ धूपयां बभूवथुः धूपयां बभूव धूपयां बभूव धूपयां बभूविव धूपयां बभूविम ततः असिलिटि धूपयामास धूपयामासतुः धूपयामासुः धूपयामासिथ धूपयामासतुः धूपयामास धूपयामास धूपयामासिव धूपयामासिम आत्मनेपदपक्षे धूपयाञ्चक्रे धूपयाञ्चक्राते धूपयाञ्चक्रिरे धूपयाञ्चकृषे धूपयाञ्चक्राथे धूपयाञ्चक्रुड्वे धूपयाञ्चक्रे धूपयाञ्चकृवहे धूपयाञ्चकृमहे लुटि परस्मैपदपक्षे धूपयिता धूपयितारौ धूपयितारः धूपयितासे धूपयितासाथे धूपयिताध्वे धूपयिताहे धूपयितास्वहे धूपयितास्महे आत्मनेपदपक्षे धूपयिता धूपयितारौ धूपयितारः धूपयितासे धूपयितासाथे धूपयिताध्वे धूपयिताहे धूपयितास्वहे धूपयितास्महे ओ मया परस्मैपदपक्षाणि रूपाणि सम्यक् नोक्तानि वा अस्तु पुनः वदामि धूपयिता धूपयितारो धूपयितारः धूपयितासे धूपयितासि धूपयितास्थः धूपयितास्थ धूपयितास्मि धूपयितास्मः अस्तु लृटि परस्मैपदपक्षे धूपयिष्यति धूपयिष्यतः धूपयिष्यन्ति धूपयिष्यसि धूपयिष्यथः धूपयिष्यथ धूपयिष्यामि धूपयिष्यावः धूपयिष्यामः आत्मनेपदपक्षे धूपयिष्यते धूपयिष्येते धूपयिष्यन्ते धूपयिष्यसे धूपयिष्येथे धूपयिष्ये धूपयिष्यावहे धूपयिष्यामहे ततः लोटि परस्मैपदपक्षे धूपयतु धूपयतात् धूपयतां धूपयन्तु धूपय धूपयतात् धूपयतं धूपयत धूपयानि धूपयाव धूपयामः आत्मनेपदपक्षे धूपयतां धूपयेतां धूपयन्तां धूपयस्व धूपयेथां धूपयध्वं धूपयै धूपयावहै धूपयामहै लङि परस्मैपदपक्षे अधूपयत् अधूपयताम् अधूपयन् अधूपयः अधूपयतम् अधूपयत अधूपयम् अधूपयाव अधूपयाम आत्मनेपदपक्षे अधूपयता अधूपयेथाम् अधूपयन् अधूपयध्वम् अधूपये अधूपयावहि अधूपयामहि विधिनिः परस्मैपदपक्षे धूपयेत् धूपयेतां धूपयेयुः धूपयेः धूपयेतं धूपयेत धूपयेयं धूपयेव धूपयेम आत्मनेपदपक्षे धूपयेत धूपयेत् धूपयेतां धूपयेयुः धूपयेः धूपयेतं धूपयेत धूपयेयं धूपयेव धूपयेम आत्मनेपदपक्षे तत्र रूपाणि भवन्ति धूप्यात् धूप्यास्तां धूप्यासुः धूप्याः धूप्यास्तं धूप्यास्त धूप्यासं धूप्यास्व धूप्यास्म ततः आत्मने नाम धूप्यात् इत्येतस्य आशीर्णि आत्मनेपदपक्षरूपाणि भवन्ति धूपयीशिष्ठ धूपयीशीयास्तां धूपयीशीरन् धूपयीशिष्ठाः धूपयीशीयास्थां धूपयीशीढ्वं धूपयीशीय धूपयीशीवै धूपयीशीमहि लुङि तत्र अदूधुपत् अदूधुपदाम् अदूधुपन् अदूधुपः अदूधुपदम् अदूधुपदा अदूधुपम् अदूधुपाव अदूधुपाम आत्मनेपदपक्षे अदूधुपम् अदूधुपाव अदूधुप अदूधुपेताम् अदूधुपन् अदूधुप अदूधुपन्त अदूधुपथाः अदूधुपेथाम् अदूधुपध्वम् अदूधुपे अदूधुपावहि अदूधुपामहि एवं खलु अस्य लृङ्लकारे परस्मैपदपक्षे रूपाणि भवन्ति अधूपयिष्यत् अधूपयिष्यताम् अधूपयिष्यन् अधूपयिष्यः अधूपयिष्यतम् अधूपयिष्यत अधूपयिष्यम् अधूपयिष्याव अधूपयिष्याम आत्मनेपदपक्षे अधूपयिष्यत अधूपयिष्येताम् अधूपयिष्यन्त अधूपयिष्यथाः अधूपयिष्येथाम् अधूपयिष्यध्वम् अधूपयिष्ये अधूपयिष्यावहे अधूपयिष्यामहि अधूपयिष्यावहि अधूपयिष्यामहि इति अस्य धातोः रूपाणि भवन्ति अग्रे धातुः वर्तते विच्छ इति विच्छ जीवशु शुथ इत्यादयः वर्तन्ते तन्नाम तत्र विशिष्टार्थे एचन धातवः सन्ति
भाषार्थेपि अत्र विच्छधातोः पठनम् अधुना कर्तव्यं वर्तते। धूपधातुस्तु पठितः। विच्छ अनन्तरं चीव इति अस्ति, तदर्थमपि सज्जाः भवामः। अस्तु, आदौ विच्छ इत्येतस्य रूपाणि वदामः। अयमपि इदित् नास्ति, अतः अत्रापि परस्मै नाम अणिचपक्षे एव रूपाणि भविष्यन्ति। तत्र लटिपरस्मैपदपक्षे विच्छयति, विच्छयतः, विच्छयन्ति, विच्छयसि, विच्छयथः, विच्छयथः, विच्छयामि, विच्छयावः, विच्छयामः। आत्मनेपदपक्षे विच्छयते, विच्छयेते, विच्छयन्ते, विच्छयसे, विच्छयेथे, विच्छयेथे, विच्छयध्वे, विच्छये, विच्छया। मध्यमपुरुषं पुनः वदामः। विच्छयसे, विच्छयेथे, विच्छयध्वे, विच्छये, विच्छयावहे, विच्छयामहे। तदनन्तरम् अग्रे लकारः भवति नाम आत्मनेपदपक्षे विच्छयते, विच्छयेते, विच्छयन्ते, विच्छयसे, विच्छयेथे, विच्छयध्वे, विच्छये, विच्छयावहे, विच्छयामहे। लिटिपरस्मैपदपक्षे विच्छयाञ्चकार, विच्छयाञ्चक्रतुः, विच्छयाञ्चक्रुः, विच्छयाञ्चकर्थ, विच्छयाञ्चक्रतुः, विच्छयाञ्चक्र, विच्छयाञ्चकार, विच्छयाञ्चकर, विच्छयाञ्चकृव, विच्छयाञ्चकृम। ततः लिटिभुवि अथवा भुवि लिटि। विच्छयां बभूव, विच्छयां बभूवतुः, विच्छयां बभूवुः, विच्छयां बभूविथ, विच्छयां बभूवथुः, विच्छयां बभूव, विच्छयां बभूव, विच्छयां बभूविव, विच्छयां बभूविम। असिलिटि। विच्छयामास, विच्छयामासतुः, विच्छयामासुः, विच्छयामासिथ, विच्छयामासतुः, विच्छयामास, विच्छयामास, विच्छयामासिव, विच्छयामासिम। लृटि। विच्छयाञ्चकार, विच्छयाञ्चक्रतुः, विच्छयान् नैव लिटि आत्मनेपदपक्षे विच्छयाञ्चक्रे, विच्छयाञ्चक्राते, विच्छयाञ्चक्रिरे, विच्छयाञ्चकृषे, विच्छयाञ्चक्राथे, विच्छयाञ्चक्रिड्भे, विच्छयाञ्चक्रे, विच्छयाञ्चक्रिवहे, विच्छयाञ्चक्रिमहे। तदनन्तरं लुटिपरस्मैपदपक्षे विच्छयिता, विच्छयितारौ, विच्छयितारः, विच्छयितासि, विच्छयितास्थः, विच्छयितास्थ, विच्छयितास्मे, विच्छयितास्वः, विच्छयितास्मः। आत्मनेपदपक्षे विच्छयिता, विच्छयितारौ, विच्छयितारः, विच्छयितासे, विच्छयितासाथे, विच्छयिताध्वे, विच्छयिताहे, विच्छयितास्वहे, विच्छयितास्महे। लुटः अनन्तरं लृट्, तस्य परस्मैपदपक्षे विच्छयिष्यति, विच्छयिष्यतः, विच्छयिष्यन्ति, विच्छयिष्यसि, विच्छयिष्यथः, विच्छयिष्यथ, विच्छयिष्यामि, विच्छयिष्यावः, विच्छयिष्यामः। आत्मनेपदपक्षे विच्छयिष्यते, विच्छयिष्येते, विच्छयिष्यन्ते, विच्छयिष्यसे, विच्छयिष्येथे, विच्छयिष्यध्वे, विच्छयिष्ये, विच्छयिष्यावहि, विच्छयिष्ये, विच्छयिष्यावहे, विच्छयिष्यामहे। ततः लोटि। विच्छयतु, विच्छयतात्, विच्छयतां, विच्छयन्तु, विच्छय, विच्छयतात्, विच्छयतं, विच्छयत, विच्छयानि, विच्छयाव, विच्छयाम। आत्मनेपदपक्षे विच्छयतात्, विच्छयतां, विच्छयेतां, विच्छयन्तां, विच्छयस्व, विच्छयेथां, विच्छयध्वं, विच्छयै, विच्छयावहै, विच्छयामहै। एवं खलु। अतः इति लङ्लकार नैव लोट्लकारे रूपाणि सम्पन्नानि। अग्रे लङ्लकारः भवति, तस्य रूपाणि वदामः। अविच्छयत्, अविच्छयताम्, अविच्छयन्, अविच्छयः, अविच्छयतम्, अविच्छयत, अविच्छयम्, अविच्छयाव, अविच्छयाम इति लटि। क्षन्तव्य इति लङि परस्मैपदपक्षे। आत्मनेपदपक्षे अविच्छयत, अविच्छयेताम्, अविच्छयन्त, अविच्छयथाः, अविच्छयेथाम्, अविच्छयध्वम्, अविच्छये, अविच्छयावहि, अविच्छयामहि। ततः विधिलिङ्लकारे परस्मैपदपक्षे विच्छयेत्, विच्छयेतां, विच्छयेयुः, विच्छयेः, विच्छयेतं, विच्छयेत, विच्छयेयं, विच्छयेव, विच्छयेम। आत्मनेपदपक्षे विच्छयेत, विच्छयेयातां, विच्छयेरन्, विच्छयेथाः, विच्छयेयाथां, विच्छयेध्वं, विच्छयेय, विच्छयेवहि, विच्छयेमहि। ततः अग्रे धातुः भवति जीव भाषार्थः, नाम भाषार्थकः एव अयमपि वर्तते। आम्, ततः णिचि परतः जीवि इति धातुः अयं सिद्धः भवति। अतः तत्र
लटि परस्मैपदपक्षे चौवयति चौवयतः नैव चीवयति चीवयतः चीवयन्ति चीवयसि चीवयथः चीवयथ चीवयामि चीवयावः चीवयामः तत्र आत्मनेपदपक्षे चीवयते चीवयेते चीवयन्ते चीवयसे चीवयेथे चीवयध्वे चीवये चीवयावहे चीवयामहे भुवः अनुप्रयोगे चीवयां बभूव चीवयां बभूवतुः चीवयां बभूवुः चीवयां बभूविथ चीवयां बभूवथुः चीवयां बभूव चीवयां बभूव चीवयां बभूविव चीवयां बभूविम असिलिटि चीवयामास चीवयामासतुः चीवयामासुः चीवयामासिथ चीवयामासतुः चीवयामासतुः चीव्यामास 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 चीव्यामासिव चीव्यामासिम ततः आत्मनेपदपक्षे चीवयाञ्चक्रे चीवयाञ्चक्राते चीवयाञ्चक्रिरे चीवयाञ्चकृषे चीवयाञ्चक्राते चीवयाञ्चक्रिढे चीवयाञ्चक्रे चीवयाञ्चक्रिवहे चीवयाञ्चक्रिमहे इति आत्मनेपदपक्षरूपाणि भवन्ति लुठि परस्मैपदपक्षे चीवयतु चीवयतात् चीवयतां चीवयन्तां चीवयस्व चीवयस् नैव लुटि परस्मैपदपक्षे पुनः वदामि चीवयिता चीवयितारौ चीवयितारः चीवयितासि चीवयितास्थः चीवयितास्थ चीवयितास्मि चीवयितास्वः चीवयितास्मः आत्मनेपदपक्षे चीवयिता चीवयितारौ चीवयितारः चीवयितासे चीवयितासाथे चीवयिताध्वे चीवयिताहे चीवयितास्वहे चीवयितास्महे लृटि परस्मैपदपक्षे चीवयिष्यति चीवयिष्यतः चीवयिष्यन्ति चीवयिष्यसि चीवयिष्यथः चीवयिष्यथ चीवयिष्यामि चीवयिष्यावः चीवयिष्यामः आत्मनेपदपक्षे चीवयिष्यते चीवयिष्येते चीवयिष्यन्ते चीवयिष्यसे चीवयिष्येथे चीवयिष्यध्वे चीवयिष्ये चीवयिष्यावहे चीवयिष्यामहे इति लृटि ततः लोटि परस्मैपदपक्षे चीवयतु चीवयतात् चीवयतां चीवयन्तु चीवय चीवयतात् चीवयतं चीवयत चीवयानि चीवयाव चीवयाम आत्मनेपदपक्षे चीवयता एवं चीवयतां चीवयेतां चीवयन्तां चीवयस्व चीवयेथां चीवयध्वं चीवयै चीवयावहै चीवयामहै ततः लङि परस्मैपदपक्षे अचीवयत् अचीवयताम् अचीवयन् अचीवयः अचीवयतम् अचीवयत अचीवयम् अचीवाव अचीवाम आत्मनेपदपक्षे अचीवयत अचीवयेताम् अचीवयन्त अचीवयथाः अचीवयेथाम् अचीवयध्वम् अचीवये अचीवयावहि अचीवयामहि लृङि चीवेत् चीवेत् चीवेयातां चीवेरन् चीवेः चीवेथं नैव चीवयेत् चीवयेयातां चीवयेध्वं चीवयेय नैव चीवयते चीवयेते चीवयन्ते चीवयसे चीवयेथे चीवयध्वे चीवये चीवयावहे चीवयामहे इति आत्मनेपदपक्षे आशीलिङ्गि परस्मैपदपक्षे चीव्यात् चीव्यास्तां चीव्यासुः चीव्याः चीव्यास्तं चीव्यास्त चीव्यासं चीव्यास्व चीव्यास्म आत्मनेपदपक्षे अचा चीवयिषीष्ट चीवयिषीयास्तां चीवयिषीरन् चीवयिषीष्ठाः चीवयिषीयास्तां चीवयिषीढ्वं चीवयिषीय चीवयिषीमहि चीवयिषीमहि ततः अग्रे आर्जादिनाम आडश्च इत्यस्य प्रवृत्त्या तत्र लुङि एवं खलु आडजादिनाम् आटश्च अचीचिवत् अचीचिवताम् अचीचिवन् अचीचिवः अचीचिवतम् अचीचिवत अचीचिवम् अचीचिवाव अचीचिमाम चिवाम आत्मनेपदपक्षे अचीचिवत अचीचिवेताम् अचीचिवन्त अचीचिवथाः अचीचिवेथाम् अचीचिवध्वम् अचीचिवे अचीचिवावहि अचीचिवामहि लृङि परस्मैपदपक्षे अचीवयिष्यत् अचीवयिष्यताम् अचीवयिष्यन् अचीवयिष्यः अचीवयिष्यतम् अचीवयिष्यत अचीवयिष्यम् अचीवयिष्याव अचीवयिष्याम आत्मनेपदपक्षे अचीवयिष्यत अचीवयिष्येताम् अचीवयिष्यन्त अचीवयिष्यथाः अचीवयिष्येथाम् अचीवयिष्यध्वम् अचीवयिष्ये अचीवयिष्यावहि अचीवयिष्यामहि इति अत्र एते धातवः भवन्ति
अद्यतनपाठे तावत् एतावानेव विषयः भवतु। वयम् अग्रिमं धातुमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अत्रैव मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 30 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अग्रिमं धातुमादाय अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः।